Gita session by our UKG A section students. प्रणम्य शिरसा देवा गौरी पुत्रं विनायकं भक्तवास स्मरे नित्यं आयोत्कमता सिद्धाये श्रीमद् भगवद्गीता अथ प्रथमोऽध्यायः अर्जुन विषादयोगः धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्कद आचार्यमुपसंगम्य राजा वचनमब्रवीत् पश्येतं पाण्डुपुत्राणाम् आचार्यमहतीं चमु व्यूढं द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शूरमहेषु सह भीमार्जुनसमायुधि युयुधानो अदष्ट रूपदष्ट महारथः दुष्टकेतुष्टे कितानाः काशीराजष्ट वीर्यवान् कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथः अस्माकं तु विशिष्टाः तानि बोधा विजोत्तम नायक मम सैन्यस्य सन्निहतं ताम्रमीमिते भवान् भीष्मस्तकर्णश्च रूपश्च समितिं जयः अस्मत्तामाविकर्णश्च सौमदत्ते सतैव च अन्ये च बहवः शूराः मदत्ते यत्ता जीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं पिदमेतेषा बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्मनेवाभिरक्ष्यन्तो भवन्तः सर्वे हि तस्य सञ्जनयं हर्ष कुरु वृद्धा पितामहः सिंहनादं युधायुचं शङ्खं दद्मौ प्रतापवान् ततः शङ्कास्तभेदश्च वनाक गोमुखाः सहसैव क्यहन्यन्तं शशाब्रास्तुमुलो भवत् ततः श्वेते हयद्युक्तै महती स्यन्दनस्थितौ माधव पाण्डवाश्चैव दिव्यौ शङ्खं जयुमतोः पाञ्चजं ऋषिकेश देवदत्तं धनञ्जयः पौण्डरन्मौ महाशङ्खं भीमकर्मारुकोदयः अनन्तविजयं राजा कुन्तिपुत्रो युधिष्ठिरः नकुलसहदेवश्च सुघोषा मणिपुष्पकौ काशश्च परमेश्वासः शिखण्डी च महारथः दुष्टाद्युम्नो विराजश्च सात्यकिश्च पराजितः द्रुपदो
जायते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयाम्यच्युत यावदेतन्निरीक्षेऽहं योद्धुकामनवस्थितं कैर्मया सह योद्धव्यम् अस्मे रणसमुद्यमे योऽस्ति वेचेऽहम् एतेऽत्र समागताः दातरासस्य दुर्बुद्धे युद्धे प्रियचिकीर्षवः एवमुक्तो ऋषिकेश गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमं भीष्मद्रोणा प्रमुखराः सर्वेषां च महीक्षितम् उवाच पश्येतान् समवेतान् पुरोनिति तत्र पश्यन् स्थितान् पार्थः पितॄन्नता पितामहः आचार्य मातुलां भ्राता पुत्रान् पौत्रान् सखीं स्थितं श्वशुरान् सुहृदयश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेय सर्वान् बन्धूनवस्थितान् रूपया परया विष्टेयं विषीदन्निदमब्रवीत् अर्जुन विशाच हेमं भजनं कृष्ण युयुत्सु समुपस्थितः सीदन्ते मम गात्राणि मुखं च परिशुष्यति वेपतुष्वा शरीरे मे रोमहर्षस्तजायते गान्धीमं संसते हस्तान् वक्षैव परिदक्ष्यते न च शक्नोम्यवस्था प्रभृति मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयो न पश्यामि हत्वा स्वजनमाहवेत् न कांक्षे विजयं कृष्ण न च राज्यं सुखानि च किन्नो न गोविन्द किं भोगजीविते तव येषामर्थे काङ्क्षितं नो राज्यं भोगाः सुखानि च त इमेव स्थितानि युद्धे प्राणं त्यक्त्वा धनानि च पितरं पुत्राः तथैव च पितामहः मातुलः श्वशुरपौत्राः सम्बन्धिनस्तथा एतान् हन्तुमिच्छामि न कोऽपि मधुसूदन अपि त्रैलोक्यं
लोकसंविघ्नमानसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः. Thank you. ಆ್ಯಕ್ಚುಲಿ ಶ್ರುತಿ ಮ್ಯಾಮ್ ನನ್ನ ಹತ್ರ ಕೇಳಿದ್ರು ಇನ್ ಕೇಸ್ ಪೇರೆಂಟ್ಸ್ಗೆ ಏನಾದರೂ ಬೋರ್ ಆಯ್ತಾ ಅಂತ ಕೇಳಿ ಅಂತ. ನಿಮ್ಮ ಚಪ್ಪಾಳೆ ಹೇಳ್ತಾ ಇದೆ ದಟ್ ಯು ಆರ್ ನಾಟ್ ಎಟ್ ಆಲ್ ಬೋರ್ಡ್ ಅಂತ. Right? Yes. Actually, it is not easy for UKG students To come and face the audience, that too for 15 minutes continuously without any mistakes, ಭಗವದ್ಗೀತೆ ಹೇಳೋದು. Even I cannot do it. ನನ್ನ ಕೈಲಾಗಲ್ಲ. ಮ್ಯಾಮ್ ಯು ಆರ್ ಡೂಯಿಂಗ್ ಅ ಗ್ರೇಟ್ ಜಾಬ್. ಸುನೀತಾ ಮ್ಯಾಮ್ಗೊಂದು ಜೋರಾದ ಚಪ್ಪಾಳೆ ಬರಬೇಕು. ಇಟ್ ಇಸ್ ಹರ್ ಟ್ರೈನಿಂಗ್. ಹ್ಯೂಜ್ ರೌಂಡ್ ಆಫ್ ಅಪ್ಲಾಸ್. ವಾಟ್ ಅ ಟೀಚಿಂಗ್. ಥ್ಯಾಂಕ್ ಯು ಮ್ಯಾಮ್. ಥ್ಯಾಂಕ್ ಯು. ನೌ ಭಯ